நாராயணீம் ஒன்பதாவது தசகம் வர்ணனை சிஷ்டிவர்ணனை ஸிதஸ்கமலோவ तव हिना विपङ्के रुहे कुतस्फीदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ता ननः चतुर्वदनताम् अगाद् विकसदष्टदृष्ट्यम्बुजां महार्णवविगूर्णितं कमलमेव तत् केवलं विलोक्य के तदुपाश्रयं तव धनुं तु नालोकयन् स एष कमलोदरे महति निस्सहायोहं हुतस्विदितमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चय सकलु नालरं द्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु दृष्टवान् तत सकलनालिका विवरमार्गगोमार्गयन् प्रयस्य सतवत्सरं किमपि नैव सन्दृष्टवान् कमलोदरे कनिषण् एकाग्रदीः समाधिबलमाददे भवदनुग्रहैकाग्रही सतेन परिवत्सरै दृढसमाधिबन्धो लसत् प्रबोधविशदीकृत सकलु पद्मिनीसम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीहि भुजगभोगभागाश्रयं किरीटमकुटोलसत्कटकहारकेयूरयो मणिस्फुरितमेकलं सुपरिवीतपीडाम्बरं कलाय कुसुमप्रभम् गलतलोलसत्कौस्तुभं वपुष्टदयि भावये कमलजन्मने दर्शितं श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषिधिष्ठादृशोः कुरुष्वधियमासु मे भुवननिर्मितौ कर्मटां इति द्रुहणवर्णित स्वगुणबं हि मा पाहि मां लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विदे भवद्वकिलसादनी मयि च भक्तिरत्युत्कटेत् उदीर्यगिरमाददा मुदितचेतसंवेदसं शतं कृततपास्ततः सकलु दिव्यसंवत्सरान् अवाप्य च मतिबलं च पूर्वादिकाम् औदेश्यकिलकम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितपवनपातशी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्यभुवनत्रयीं प्रववृते प्रजा

அல்லது அவன் நாம் நைவேத்தியம் பண்ணலாம் பொதுவாகவே ஜன்மாஷ்டமியும் போதும் நாம் இதெல்லாம் நைவேத்தியம் செய்வோம் அதுபோல் நாராயணிய பாராயணம் போதும் இந்த நைவேத்தியங்களை நாம் செய்யலாம் அதையும் தவிர சில குறிப்பிட்ட தசகங்களுக்கு பிரத்யேகமாக சில நைவேத்தியங்கள் உண்டு நான் அந்தந்த தசகங்கள் படிக்கும் பொழுது என்ன நைவேத்தியம் அப்படிங்கிறத சொல்லிகிட்டே வரேன் நீங்கள் அதை குறிச்சிக்கலாம் நமஸ்காரம்